भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्य प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्य प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्य प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्य प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्य प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्य प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्य प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्य प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्य प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्य प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्य प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्य प्रचोदयात्। ॐ ह्रां
महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः प्रचोदयात्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ भास्कराय पुत्रं देहि महातेजसे धीमहि तन्नो सूर्यः